जय गुरुजी। अथ श्री शिव महापुराणे प्रथम्या विद्वेश्वर संहिता अथ षष्ठोऽध्यायः। नन्दिकेश्वर उवाच। पुरा कदाचिदोगीन्द्र विष्णुर्विशदरासन सुष्वापपरया भूत्या स्वानुगैरपि संवृत। यदृच्छया गतस्तत्र ब्रह्मा ब्रह्मविदाम्बर अपृच्छत पुण्डरीकाक्ष शयानं सर्वसुन्दरं कस्त्वं पुरुष वच्छेषे दृष्ट्वा मामपि दृप्तवत् उत्तिष्ठ वत्समापश्य तव नाथमिहाय गत। आगतं गुरुमाराध्यं दृष्ट्वा यो दृप्तवञ्चरेत् द्रोहिणस्तस्य मूढस्य प्रायश्चित्तं विधीयते इति श्रुत्वा वचः क्रुद्धो बहिशान्तवदाचरन् स्वस्तिते स्वागतं वत्स तिष्ठपीठमितो विश। किमु ते व्यग्रवक्त्रं विभाति विषमेक्षणं। ब्रह्म उवाच। वत्स विष्णो महामान मागतं कालवेगत पितामहश्च जगत पाता च तव वत्सक। विष्णुवाच। मत्स्थं जगदिदं वत्स मनुष्ये त्वं हि चोरवत् मन्नाभिकमलाज्जातः पुत्रस्त्वं भाषसे वृथा। नन्दिकेश्वर उवाच। एवं हि वदतोस्तत्र मुग्धयोरजयोस्तदा अहमेव वरो त्वमहं प्रभुरहं प्रभुः। परस्परं हन्तु कामो चक्रतु समरोद्यमं युयुधाते मरो वीरो हंसपक्षेन्द्रवाहनो वैरज्या वैष्णवाश्चैवं मिथो युयुधिरे तदा तावद्विमान् गतय सर्वा वेदेव जातय दिदृक्षवः समाजग्मु समरं तं महाद्रुतं क्षिपन्त पुष्पवर्षाणि पश्यन्त स्वैरमबरे सुपर्णवाहनस्तत्र क्रुद्धो वै ब्रह्मवक्षसि मुमोच बाणनासहान स्त्रांश विविधान बहून्। मुमोचाथ विधि क्रुद्धो विष्णुरुरसिदुःसहान् बाणानलसङ्काशान् स्त्रांश बहुशस्तदा तदाश्चर्यमिति स्पष्टं तयो समरगोचरम्। समीक्ष्य दैवतगणाः संशशुर्भृशमाकुला ततो विष्णु सुसङ्क्रुध्य स्वसनव्यसनकर्षित माहेश्वरास्त्रं मतिमान् सन्दधे ब्रह्मणोपरि ततो ब्रह्मा भृशं क्रुध्य कम्पयन् विश्वमेव हि अस्त्रं पाशुपतं घोरं सन्दधे विष्णुवक्षसि ततस्तदुत्थितं व्योम्नि तपनायुक्तसन्निभं सहस्रमुखमत्युग्रं चण्डवातभयङ्करम् अस्त्रद्वयमिदं तत्र ब्रह्मविष्णोर्भयङ्करम् इत्थं बभूव समरं ब्रह्मविष्णो परस्परं ततो देवगणा सर्वे विषण्णा भृशमाकुला ऊचु परस्परं तात राजक्षोभे यथा द्विजा सृष्टिस्थितिश्च संहारस्तरोभावोऽप्यनुग्रह यस्मात् प्रवर्तते तस्मै ब्रह्मणे च त्रिशूलिने अशक्यमन्येरदनुग्रहं विना तूणक्षयोऽप्यत्र यदृच्छया क्वचित् इति देवाभयं कृत्वा विचिन्वन्त
शिवक्षयं जम्मूकैलासशिखरं यत्रस्ते चन्द्रशेखर दृष्ट्वैव मम राग्रष्ट पदं तत्पारमेश्वरं प्रणेमु प्रणवाकारं प्रविष्टास्तत्र संज्ञनी तेऽपि तत्र सभामध्ये मण्डपे मणिविष्टरे विराजमानं मया ददृशुद्रेव पुङ्गवं सव्योत्तरेत्तरपदं तदर्पितकारम्बुजम् स्वगणे सर्वतो जुष्टं सर्वलक्षणलक्षितं विद्यमानं विशेषज्ञे स्त्रीजने स्त्रीप्रभावने शंस्यमानं सदा वेदैरनुगृह्णन्तमीश्वरं दृष्ट्वैवमीशममराः सन्तोषसलिलेक्षणा दण्डवदुरतो वत्स नमश्वक्रुर्महागणा तानवेक्ष्य पतिर्देवान् समीपे चाह्ययदृणे अथ संहादयन् देवान् देवो देवशिखामणि अवोचदथ गम्भीरं वचनं मधुमङ्गलम् इति श्रीशिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायां देवानां कैलासयात्रा